तद्विश्व विष्णोः अणीयसा विरजेन आत्मनायकं नमस्कृतं ब्रह्मविदाम् उपैति कल्पायुषो यद् विबुधा रमन्ते एतदुक्तम् एवं किल अनन्तरम् अथो अनन्तस्य मुखानलेन दन्दह्यमानं सनिरीक्ष्य विश्वं निर्याति सिद्धेः सिद्धेश्वर जुष्टदिष्ट्यं यद्वै पराध्यं तदुपारमेष्ठ्यम् अनन्तरं ब्रह्मप्रलयकाले ब्रह्माण्डस्य तदावरणानाञ्च लयः भवति इति उच्यते। अनन्तरं तदानीं चतुर्मुखब्रह्मा भवति। एवं तत्त्वाभिमानिनः वर्तन्ते। अथ च पृथिव्यादि तत्त्वानि यानि वर्तन्ते तदतिक्रम्य ज्ञानिनः पुनः मोक्षं प्राप्नुवन्ति। तस्य क्रमः इदानीम् अत्र उच्यते। कथं गच्छन्ति इति तद् उच्यते। ततः पूर्वं किम् उच्यते इदानीं? महरादिलोकं प्राप्य ज्ञानिनः ब्रह्मप्रलयकाले सत्यलोकं प्रति प्रथमतः आगमिष्यन्ति इति उच्यते। अथो अनन्त इदानीं सान्तानिकलोकेषु विहरतां ज्ञानिनां ब्रह्मणा सह मुक्तिं वक्तुं सान्तानिकलोकेभ्यः निर्गमने कारणं वदन् सत्यलोकप्राप्तिं तावदाह इति उक्तम्। एवञ्च अथो अनन्तस्य अथ स्थितिकालसमाप्त्यनन्तरं स ज्ञानिनां सङ्गः यः वर्तते सः सङ्गः अनन्तस्य इत्यस्य अर्थः कः? अनन्तः इत्यस्य शेषः इति न अर्थः। शेषान्तर्गतस्य सङ्कर्षणस्य मुखानलेन दन्दह्यमानं यदा ब्रह्मप्रलयकालः समागच्छति तदानीं शेषान्तर्गतः सङ्कर्षणनामा भगवान् विष्णुः वर्तते। तन्मुखात् अनलमागच्छति, दीर्घमनलमागच्छति। तेन मुखानलेन मुखनिर्गत अग्निना दन्दह्यमानं पुनः पुनः अतिशयेन च दह्यमानं भवति। इदं सर्वं विश्वम् इदं सर्वं जगत् तद्निरीक्ष्य ज्ञानिनः अर्थात् महाप्रलयं प्राप्तम् अवलोक्य ज्ञानिनः किं कुर्वन्ति? ते यत् सिद्धेश्वरैः जुष्टानि सिद्धेश्वरैः सेवितानि यानि विमानानि वर्तन्ते तादृश विमानवान् लोकः वर्तते। स एव लोकः सत्यलोकः। अपि च द्वैपरार्ध्यम् इति उक्तम्। परार्धद्वयकालं तत्पारमेष्ठ्यं परमेष्टिना ब्रह्मणा अधिष्ठितं सत्याख्यं यत् स्थानं वर्तते अर्थात् सत्यलोकः इति ब्रह्मणः यः लोकः वर्तते तं लोकं प्रति तत् स्थानं प्रति ज्ञानिनः आगमिष्यन्ति। कस्मात्? महर्लोके केचन भवन्ति, जनलोके तपोलोके इयं ज्ञानिनः अस्मात् शरीरात् उत्क्रम्य क्रमेण मार्गान् अतिक्रम्य तान् लोकान् ये ज्ञानिनः सेविताः संप्राप्ताः ते इदानीं सर्वे ज्ञानिनः ब्रह्मप्रलयकाले पुनः साक्षात् ते सत्यलोकं प्रति आगमिष्यन्ति इति उच्यते। एवञ्च तत्र शेषान्तर्गतः सङ्कर्षणरूपं भगवतः वर्तते। अतः ब्रह्मप्रलयकाले सङ्कर्षणमुखेन अनलम् आगच्छति इति उच्यते। एवञ्च तत्र सत्यलोके पुनः सिद्धपुरुषाणां विमानानि सन्ति। तैः विमानैः पूरितं तत् जगत् तत् स्थानं ब्रह्मणस्थानं
सत्यलोकः इति उच्यते। एवञ्च अनन्तरं पुनः उच्यते अथोऽनन्तस्य मुखानलेन दन्दह्यमानं स निरीक्ष्य विश्वं निर्याति सिद्धेश्वर जुष्टदिष्ट्यं यद्वै परार्ध्यं तदुपारमेष्ठ्यम् इति उक्तम्। अथ अनन्तस्य मुखानलेन दन्दह्यमानं स निरीक्ष्य विश्वं निर्याति सिद्धेश्वर जुष्टदिष्ट्यं यद्वै परार्ध्यं पारमेष्ठ्यं तद् निर्याति इति। कः निर्याति? सः निर्याति। सः नाम ज्ञानिसङ्गः। सः महरादिलोकेषु स्थितः यः ज्ञानिसमूहः वर्तते सः ज्ञानिसङ्गः समूहः निर्याति। कः निर्याति? सः निर्याति। सः किं निर्याति? पारमेष्ठ्यं निर्याति। कीदृशं पारमेष्ठ्यं? यद्वै परार्ध्यं। पुनः कीदृशं? सिद्धेश्वर जुष्टदिष्ट्यं तादृशं पारमेष्ठ्यं। किं कृत्वा? निरीक्ष्य। किं निरीक्ष्य? विश्वं निरीक्ष्य। कथं भूतं विश्वं? दन्दह्यमानं विश्वं। केन? मुखानलेन। कस्य? अनन्तस्य। कदा? अथ। अतः। अथो अथ इति वर्तते। अथो इत्यस्यापि अनन्तरम् इत्यर्थः, अथ इत्यस्यापि अनन्तरम् इत्यर्थः। अतः अथो इति अव्ययमेव, अथ इत्यपि अव्ययमेव। अथो, अतः अथो अनन्तस्य मुखानलेन विश्वं दन्दह्यमानं सः ज्ञानिसङ्गः निरीक्ष्य सिद्धेश्वर जुष्टदिष्ट्यं पारमेष्ठ्यं यद्वैपराद्यं तद् निर्याति इत्यर्थः। अर्थात् ज्ञानिनां यद्वैपराद्यम् इत्यस्य अर्थः कः? द्विपरार्धकालपर्यन्तं सुखभोगः सत्यलोके भवति। अतः तादृशस्थानं भवति ब्रह्मणः सत्यलोकः तत्स्थानम्। अतः द्विपरार्ध्यम् इति उच्यते। द्विपरार्धकालपर्यन्तं सुखभोगः तत्स्थाने भवति। अतः पारमेष्ठ्यम् इत्यस्य सत्यलोकः इत्यर्थः, ब्रह्मणस्थानम्। अथो अनन्तस्य मुखानलेन दन्दह्यमानं स निरीक्ष्य विश्वं निर्याति सिद्धेश्वर जुष्टदिष्ट्यं यद्वै परार्ध्यं तदुपारमेष्ठ्यम् अभूत्। अनन्तरं सत्यलोकस्य इतरलोकेभ्यः किं वैशिष्ट्यं वर्तते इति चेत् इदानीं पुनः तदुच्यते। न यत्र शोको न जरा न मृत्युः नाधिर्न चोद्वेगरुते कुतश्चित् यश्चित्ततोदः क्रियया अनिदं विदां दुरन्तदुःखप्रभवानुदर्शनात्। अनन्तरं सः लोकः कीदृशः वर्तते इति चेत् न यत्र शोकः, सत्यलोके कदापि शोकस्य वार्तापि नास्ति। जरा वर्तते वा? जरास्पर्शोऽपि नास्ति, जरा नास्ति। किं मरणमस्ति वा? न मरणं न मृत्युः नादिः। आदिः मानसिकी पीडा, मानसिकरोगः। एवञ्च मानसिकरोगः भवति वा सत्यलोके? न भवति। न च उद्वेगः। एवञ्च उद्वेगः भयम्, उद्वेग इत्यस्य भयम् इत्यर्थः। न भयं, भयं न भवति तत्र। एवम् अज्ञानिनः, अज्ञानिनां निषिद्धकर्माचरणेन दुःखजन्मानि यानि भवन्ति तद्दृष्ट्वा मनः तत्र नैव खेदति। खिद्यति वा मनः? तत्र न खिद्यति।
अतः यश्चित्ततोदः क्रियया अनिदं विदां दुरंत दुःख प्रभवानुदर्शनात् तत्र तदपि न भवति इति उक्तम्। तस्य पुनः आचार्यैः अत्र तात्पर्यं बहुधा लिखितम्। अनिदं विदाम् इत्यस्य अर्थः कः? इदं विदाम् अनिदं विदाम्। इदं नाम ब्रह्म, इदं विदाम् ब्रह्मज्ञानिनः इत्यर्थः। अनिदं विदाम् इत्यस्य अब्रह्मविदाम् अज्ञानिनः ब्रह्मज्ञानशून्याः इत्यर्थः। दुरंत दुःखं च प्रभवश्च तत्र दुरंत दुःख प्रभवानुदर्शनात् इति वर्तते। दुरंत दुःखं च प्रभवश्च इति दुरंत दुःख प्रभवे प्रभवञ्च प्रभवश्च दुरंत दुःख प्रभवौ इति भवति। सर्व दुःख विहीनाः ये मुक्ताः प्रायस्तु तादृशाः अमुक्तास्तु जनाद्येषु विशेषेण तु सत्यगाः इति वराहपुराणे एतद्वाक्यं वर्तते। अतः ऋते ऋते इत्यस्य अर्थः कः? तत्र न यत्र शोकः, शोको नास्ति इति उक्तं, जरा नास्ति, मृत्युर्नास्ति, आधिर्नास्ति, भयं नास्ति, ऋते कुतश्चित् इति वर्तते। ऋते इत्यस्य अर्थः कः? विहाय इति नार्थः अत्र। ऋते ऋतं नाम सत्यलोकः, ऋते सत्यलोके इत्यर्थः। सत्यलोके कुतश्चित् कस्मादपि अनिदं विदां ब्रह्मज्ञान शून्यानां अनिदं विदां ब्रह्मज्ञान शून्यानां शून्यानां यत् दुःखं भवति निरन्तरं यद् अज्ञानिनां कृते यत् निरन्तरं दुःखम् उपजायते तादृश दुःखेन मनसि यः खेदः अस्माकं जायते तादृश खेदोऽपि नास्ति इति उच्यते अत्र इदानीम्। अर्थात् बहुतर खेदः बहुतर दुःखम् अत्र न भवति। अज्ञानेन किं भवति? अस्माकं विशेषरूपेण विविध दुःखानि अनुभवामः वयम् अज्ञानेनैव। एवञ्च अज्ञानं नाम ब्रह्मज्ञानशून्यानां कृते यद् अज्ञानं वर्तते तेन अज्ञानेन तेषां जीवने महद्दुःखं भवति। तादृश दुःखम् अनुभूय मानसिकक्लेशः यः अस्माकं संसारे इदानीं जायते तादृश कश्चन दुःखलेशोऽपि दुःखगन्धोऽपि सत्यलोके न भवति इति उच्यते। इदानीं तदेव उक्तं यच्चित्ततोदः अनिदं विदां यच्चित्ततोदः भवति तत् न भवति तदेव उच्यते। दुरंत दुःखं च प्रभवश्च इति अत्र उक्तम्। अनन्तरं मुक्ताः ये वर्तन्ते ते सर्वात्मना दुःखरहिताः। जनलोकादिषु विद्यमानाः ज्ञानिनः नैव मुक्ताः, अमुक्ताः। परन्तु महर्लोके जनलोके तेषु लोकेषु विद्यमानाः ज्ञानिनः मुनयः प्रायः दुःखरहिताः एव। विशेषरूपेण सत्यलोकस्थजनाः दुःखरहिताः इति वराहपुराणे उक्तं वर्तते। तदेव उक्तं सर्वदुःखविहीना ये मुक्ता प्रायस्तु तादृशाः अमुक्तास्तु जनाद्येषु विशेषेण तु सत्यगाः इति वाराहवचनं वर्तते। अतः सत्यलोके विद्यमानाः यथा मुक्तानां कृते किञ्चिदपि दुःखं न भवति यथा तद्वदेव अत्रापि सत्यलोके ये भवन्ति तेषामपि दुःखादिकं किञ्चिदपि न भवति इति उक्तम्।
विष्णोर्लोकं तदैव एके यान्ति कालान्तरे परे आज्ञयैव हरेः केचित् अपूर्ते केचिदन्दसा विहृत्यैव अन्यलोकेषु मुच्यन्ते ब्रह्मणा सह एतदवश्यम् अस्माभिः ज्ञातव्यं वर्तते। पूर्वं किमुक्तं चतुर्विंशतिश्लोके किमुक्तं तत्र उक्तम् अप्रतीकालम्बनाः प्रतीकालम्बनाः इति ज्ञानिषु द्वैविध्यं वर्तते इति उक्तं। तत्र अप्रतीकालम्बनाः ये वर्तन्ते ज्ञानिनः ते वैकुण्ठलोकं प्राप्नुवन्ति इति पूर्वमेव अस्माभिरुक्तं। परन्तु सर्वे ज्ञानिनः एकस्मिन्नेव काले साक्षात् मोक्षं प्रति नैव गच्छन्ति इति इदानीम् उच्यते। सर्वे ज्ञानिनः एकदैव मोक्षं प्रति नैव गच्छन्ति इति वामनपुराणे एवमुक्तं। परमात्मनः ये अत्यन्तप्रियाः सन्ति ते ज्ञानिनः सन्ति भक्ताः सन्ति ते पुनः उत्क्रमणानन्तरं देहादुत्क्रमणानन्तरं साक्षात् वैकुण्ठं प्रति ते गच्छन्ति। केचित् पुनः तेषां साधनपूर्तिः न भविता वर्तते, अतः ते परमात्मनः इच्छयैव कदाचित् मोक्षं प्रति एकदा कदाचित् मोक्षं प्रति गच्छन्ति। परन्तु यावत् पर्यन्तं मोक्षसाधनं न पूर्यते तावत् पर्यन्तं ते ब्रह्मप्रलयात् पूर्वं ते वैकुण्ठं प्रति साधनप्राप्त्यनन्तरं साधनस्य मुक्त्यनन्तरम् अर्थात् परिपूर्णसाधनाः ते पुनः मोक्षं प्रति गच्छन्ति। ब्रह्मप्रलयात् पूर्वमेव गच्छन्ति वैकुण्ठं प्रति। एवञ्च अप्रतीकालम्बनानां सत्यलोके विद्यमानानां प्रतीकालम्बनज्ञानिनां महरादिलोकेषु विद्यमानानां ज्ञानिनां सर्वेषामपि मुक्तिः ब्रह्मप्रलयकाले एव। महत्तत्वाभिमानी यः ब्रह्मा वर्तते चतुर्मुखब्रह्मा तेन साकं सर्वे पुनः वैकुण्ठलोकं गच्छन्ति इति उच्यते। अतः तत्र कश्चन क्रमः वर्तते इति सर्वदुःखविहीनाः ये मुक्ताः प्रायस्तु तादृशाः अमुक्तास्तु जनाद्येषु विशेषेण तु सत्यगाः इति वाराहे। विष्णोर्लोकं तदा एव एके यान्ति एके पुनः साक्षात् उत्क्रमणानन्तरं साक्षात् विष्णुलोकं प्रति गच्छन्ति मोक्षं प्रति मुक्तिं प्रति गच्छन्ति। कालान्तरे परे अन्ये पुनः केचन वर्तन्ते ते कालान्तरे गच्छन्ति। आज्ञयैव हरे केचित् केचित् पुनः भगवदाज्ञया एव अपूर्तेः साधनस्य पूर्तिः नैव सञ्जाता अतः केचित् ते कालान्तरे गच्छन्ति। केचित् पुनः अंजसा अन्यलोकेषु विहृत्यैव जनलोक महर्लोकादिषु सत्यलोके च विहारं कृत्वा अनन्तरमेव ब्रह्मणा सह ब्रह्मप्रलयकाले ब्रह्मणा सह सर्वे मुच्यन्ते इति वामनपुराणे सुस्पष्टमुक्तम् इति। अतः ज्ञानिनां कदा मोक्षप्राप्तिः इति प्रश्नस्य इदमुत्तरं भवति। न यत्र शोको न जरा न मृत्युः नादिर्न चोद्वेगरुते कुतश्चित् यश्चित्ततोदक्रियानिदं विदं दुरन्त दुःख प्रभवानुदर्शनात् इति उक्तम्। अत्र दुरन्त दुःख प्रभवानुदर्शनात् दुरन्त दुःख प्रभवानुदर्शनात् इत्यत्र
दुरंत दुःखस्य प्रभवः इति षष्ठी तत्पुरुषस्य आश्रयणं नैव करणीयम् इति उच्यते। दुरंत दुःख अतः आचार्यैः उक्तं दुरंत दुःखं च प्रभवश्च इति उक्तम्। अर्थात् षष्ठी तत्पुरुषस्य आश्रयणे दुःखोत्पत्ति दर्शनस्यैव चित्ततोद हेतुत्वं प्राप्नोति, न दुःख दर्शनस्य। अतः अत्र द्वन्द्व एव विवक्षितः, अतः द्वन्द्व समासः अत्र आश्रितः। दुरंत दुःखञ्च प्रभवश्च इति उक्तम्। ननु सर्वात्मना शोकराहित्यं मुक्तानाम् असाधारणं प्रसिद्धं तत्कथं सत्यलोकस्थानाम् अमुक्तानाम् एतदुक्तम् इत्यतः सर्वे इति। अतः जनाद्येषु लोकेषु स्थिताः अमुक्ताः प्रायस्तु तादृशाः सर्वदुःखविहीनाः एव सत्यलोके विद्यमानाः पुनः अमुक्तास्तु विशेषेण जनादिलोकस्थां मुक्तापेक्षया विशेषेण तादृशाः। अर्थात् जनादिलोकेषु विद्यमानाः ज्ञानिनः यथा दुःखमुक्ताः ततोपि विशेषरूपेण दुःखमुक्ताः भवन्ति सत्यलोकस्थाः इत्यर्थः। तथा च तदेव तत्र मूले न यत्र इत्यादिना यत् शोकराहित्यं सत्यलोकस्थानाम् उक्तं भवति तत् न सर्वात्मना किन्तु जनलोकादि स्थितान् मुक्तान् अपेक्षया एव इत्युक्तं भवति। एवञ्च अत्र मूलश्लोकस्य योजना कथं करणीया इति चेत् यत्र ऋते इत्यस्य सत्यलोके इत्यर्थः। आदिः मनोव्यथा, यत्र अनिदं विदाम् अब्रह्मज्ञानिनां क्रियया नाम काम्य निषिद्धादिरूपया दुःखस्य प्रभवस्य नानाय दुःख प्रभवम् इति प्रत्येकरूपेण कृतम्। अतः दुःखस्य प्रभवस्य नानायोनिषु जननस्य च अनुदर्शनात् वारं वारं तत् दर्शनात् यश्चित्ततोदः मनसि खेदः अज्ञानिनां जायते खेदविशेषः सोऽपि महारादिलोकस्थितानां ज्ञानिनां नास्ति। मानसिक खेदोऽपि तेषां नास्ति। तत्पारमेष्ठ्यम् इति पूर्वेण अन्वयः। एवञ्च पवनान्तरात्मा इत्यादौ अप्रतीकालम्बनानां विष्णुलोकप्राप्तिः साक्षादेव उक्तम् इत्येतत् सर्वम् अस्माभिः पुनः पुनः उक्तमस्ति। ततो विशेषं प्रतिपद्य निर्भयस्तेनात्मना अपः अनलमूर्ध्नि च त्वरन् ज्योतिर्मयो वायुम् उपेत्य काले वायुवात्मना खं बृहदात्मलिङ्गम्। अत्रापि बहवः विषयाः निरूपिताः सन्ति। ततो विशेषं प्रतिपद्य निर्भयस्तेनात्मना अपः अनलमूर्ध्नि च त्वरन् ज्योतिर्मयो वायुमुपेत्य काले वायुवात्मना खं बृहदात्मलिंगम इति उक्तम्। अर्थात् महारादि वैकुंठ पर्यन्तं तेषु लोकेषु ये ज्ञानिनः वर्तन्ते ते पुनः ब्रह्म प्रलय काले ब्रह्मांडस्य यदा नाशः भवति अर्थात् अनंताख्य शेषः यः वर्तते तन्नियामकं यद्रूपं वर्तते संकर्षण रूपस्य भगवतः श्रीकृष्णस्य मुखात् यदनलम् अनलमागच्छति अनलः आगच्छति तेन अनलेन
सर्वाण्यपि सर्वेपि लोकाः दग्धाः भवन्ति। ब्रह्मप्रलयकाले च ब्रह्माण्डस्यापि लयो भवति। तदानीं ब्रह्मादि देवाः पुनः तैः साकं पृथिव्यावरणे पृथिव्यावरणे ये सन्ति अन्नमय अनिरुद्धः तम् अपि अपेक्ष्य तेन साकं पृथिव्यावरणस्य यदा नाशः भवति, पृथिवी इति किञ्चित् आवरणं वर्तते, तादृश आवरणस्य नाशकाले अन्नमयः कः अनिरुद्धः तेन साकं कुत्र गच्छन्ति? जलावरणम् इति वर्तते। जलावरणे अन्नमय अनिरुद्धं तत्र जलावरणे विद्यमानम् अन्नमयम् अनिरुद्धं प्राप्य तेन साकम् अग्न्यावरणगतं प्राणमयं प्रद्युम्नं प्रति गच्छन्ति। तेन साकं पुनः वायुवावरणगतं प्राणमयं प्रद्युम्नं प्राप्य तेन साकं पुनः आकाशाख्यं यदावरणं वर्तते तत्र प्राणमय प्रद्युम्नं प्राप्नुवन्ति। एवञ्च प्रलयकाले यत् भयं दुःखं भवति तद्दुःखम् एतेषां ज्ञानिनां सत्यलोकस्थितानां नास्ति। पृथिव्याब्धि प्राप्तिः केवल मोक्षमार्गत्वेन रूपेण पृथिव्यादि प्राप्तिर्भवति, न पुनः तेषाम् एतस्मिन् लोके जननादिकं नास्ति इति एतत् सर्वम् अत्र उक्तम्। एवञ्च ततो विशेषं प्रतिपद्य निर्भयस्तेनात्मना अपः अनलमूर्ध्नि च त्वरन् ज्योतिर्मयः वायुम् उपेत्य काले वायुवात्मना खं बृहदात्मलिङ्गम् इति अत्र पृथिव्याः जलस्य वायोः अनलस्य एतेषां सर्वेषाम् उल्लेखः अत्र अतएव कृतो वर्तते। ब्रह्मणा सह विशेषं पृथिवीं तेनात्मना पृथिव्यात्मना ज्योतिर्मयः इत्यस्य अग्निप्रदानः इत्यर्थः। आकाशवत् सर्वगतश्च नित्यः इति परमात्मसदृशं किञ्चित् तद्वदेव आकाशवत् सर्वगतश्च नित्यः इति उक्तं किल, अतः परमात्मसादृश्यं किञ्चिदिव भवति आकाशस्य। एवञ्च ज्ञानी कदा मोक्षं गच्छति? यदा ब्रह्मादयः देवाः ब्रह्मप्रलयकाले मोक्षं गच्छन्ति तदानीमेव अयमपि ज्ञानी मोक्षं प्राप्नोति। अत्र एतत् सर्वम् उच्यते यतः ब्रह्माण्डस्य नाशः भवति इति उक्तम्। तत्र शतकोटियोजनाख्यं योजन स्थूलत्वं शतकोटियोजनस्थूलत्वं भवति पृथिव्याः आवरणं। ब्रह्माण्डकटाहः इति यदुच्यते तत्र पृथिव्या आवरणं कियद्भवति? तत्र पृथिव्यावरणं वर्तते, जलावरणं वर्तते, अनन्तरं वायुवावरणं वर्तते। एवञ्च पृथिव्यावरणं कियत् भवति इति चेत् तदुच्यते शतकोटियोजनपर्यन्तं पृथिव्यावरणं स्थूलत्वं पृथिव्यावरणस्य स्थूलत्वं वर्तते इति उच्यते।
तत्र पृथिव्याः अंतर्यामी भगवतः रूपं किम्? अन्नमय रूपम्। एवञ्च अन्नमय रूपं किं भगवतः? अनिरुद्ध रूपम् इति उच्यते। एवञ्च अनिरुद्धेन साकम् अनन्तरं जलावरणम् इति भवति। जलात्मकं यदावरणं भवति तत्र पुनः तदन्तर्यामी कः भवति? तत्रापि अन्नमय रूपम् अनिरुद्धः यः वर्तते तादृश अनिरुद्धं प्राप्य अन्नमय अनिरुद्धेन जलावरणान्तर्यामि अन्नमय अनिरुद्धं प्राप्नुवन्ति ज्ञानिनः। अनन्तरं ज्योतिर्मय इति वर्तते। ज्योतिर्मय इत्यस्य अर्थः कः? अग्न्यन्तर्गत प्राणमय प्रद्युम्नः इत्यर्थः। एवञ्च अग्न्यात्मकम् आवरणं यद् ब्रह्माण्डस्य वर्तते तत्र अग्न्यन्तर्गत प्राणमयात्मक भगवान् प्रद्युम्नः भवति। सः प्रद्युम्नः भवति। ज्ञानिनाम् अनन्तरं पुनः वायुवन्तर्गत प्राप्त्यर्थं प्रधानं कारणम् एतदेव भवति इति एतत् सर्वम् उच्यते। अत एव तत् सर्वं कथं वा गच्छन्ति इति तत्र पूर्णरूपेण उक्तं वर्तते। एवञ्च अन्यव्याख्येषु किं लिखितं वर्तते अत्र एतस्मिन् विषये इति चेत् एवमुक्तमस्ति। तत्र अत्र यदुच्यते तत् ब्रह्म प्रलयकाले इति न, सृष्टिकाले एव अर्चिरादिमार्गेण ज्ञानी ब्रह्मलोकं प्रति यः आगच्छति, ज्ञानी योगी, सः स्वेच्छयैव स्वकीय योगबलेन ब्रह्माण्डं भित्त्वा एकैकं यदावरणं वर्तते तदावरणम् अतिक्रम्य विष्णुलोकं प्रति गत्वा विष्णुना सह ऐक्यं प्राप्नोति इति अन्येषां व्याख्यानम् अत्र वर्तते। आवरणानाम् अतिक्रमणम् उत्क्रमणं नाम किम् इति चेत् तदुच्यते। सः लिङ्गदेहयुक्तः, एवञ्च तस्य यः ज्ञानिनः लिङ्गदेहः वर्तते स च लिङ्गदेहः पृथिवी आवरणम् अतीत्य इत्यस्य पृथिव्याम् एकीभूतं भवति लिङ्गशरीरम् इति उच्यते। अनन्तरं पृथ्वीमयः यः लिङ्गदेहः वर्तते तादृशलिङ्गदेहः पुनः अप्सु लयो भवति। तदानीं सः जीवः ज्ञानी जलमयो भवति। जलमयानन्तरं पुनः तेजोमयः, वायुमयः, आकाशमयः भवति इत्यादि रूपेण। एवञ्च अहङ्कारादिलोकं प्राप्य प्रकृतौ लयस्सन् तदनन्तरं तदतिक्रम्य महावैकुण्ठलोके विष्णोः सायुज्यं प्राप्नोति इति वीरराघव व्याख्यानेऽपि एतदुक्तम्। एवञ्च आनन्दमयः यः विष्णुः मोक्षे वर्तते तेन साम्यं प्राप्य स्वयं सोऽपि जीवः आनन्दमयो भवति इति उक्तम्। अस्माभिः पुनः किञ्चिदिव अन्यथा अत्र उच्यते। ब्रह्मप्रलयकाले ब्रह्मणा साकं ज्ञानिनां मुक्तिः
परान्तकाले परिमुच्यन्ति सर्वे इति सुस्पष्टं श्रुतिः वदति। अतः प्रथममेव ज्ञानी अर्चिदादिलोकं प्राप्य साक्षादेव वैकुण्ठं प्रति गच्छति इति नार्थः। परान्तकाले परिमुच्यन्ति सर्वे इति श्रुतिर्वदति। अतः ब्रह्मणा सह इत्येव ज्ञानिनां मुक्तिः इति वक्तव्यम् इत्यपि अत्र उच्यते। हरये नमः। हरे नमः। हरे नमः। हरये नमः। त्रिविक्रमः धन्यवादः। त्रिविक्रमः ज्ञातो वा विषयः? किंचित किंचित ज्ञात। नैव ज्ञानी ब्रह्माण्डम् अतिक्रम्य मोक्षं प्रति कथं गच्छति? एवञ्च ब्रह्माण्डस्य आवरणानि कानि? एकैकम् आवरणम् अतिक्रम्य सः कथं गच्छति? तदानीं तेषु आवरणेषु मध्ये भगवतः किं किं रूपं भवति? तादृश भगवता साकम् अयं जीवः उत्तरत्र गच्छति इत्येतत् सर्वम् अत्र उच्यते। पुनः एकवारं वदामः। हरये नमः। धन्यवादः।